द्विपञ्चाशत् सर्गः वसिष्ठातिथ्यम् तं दृष्ट्वा परमप्रीतो विश्वामित्रो महाबलः प्रणम्य विधिना वीरो वसिष्ठं जपतां वरं स्वागतं तव चेत्युक्तो वसिष्ठेन महात्मना आसनं चास्य भगवान् वसिष्ठो व्याधिदेशः उपविष्ठाय च तदा विश्वामित्राय धीमते यथा न्यायं मुनिवरः फलमूलान्युपाहरत् प्रतिगृह्य च तां पूजां वसिष्ठाद्राजसत्तमः तपोग्निहोत्रशिष्येषु कुशलं पर्यपृच्छत विश्वामित्रो महातेजाः वनस्पतिगणे तथा सर्वत्र कुशलं प्राह वसिष्ठो राजसत्तमं सुखोपविष्टं राजानं विश्वामित्रं महातपाः पप्रच्छ जपतां श्रेष्ठो वसिष्ठो ब्रह्मणस्सुतः कच्चित्ते कुशलं राजन् कच्चिद्धर्मेण रञ्जयन् प्रजापालयसे वीर राजवृत्तेन धार्मिक कच्चित्ते संभृता भृत्याः कच्चित्तिष्ठन्ति शासने कच्चित्ते विजिता सर्वे रिपवो रिपुसूदन कच्चिद्बलेषु कोशेषु मित्रेषु च परं तप कुशलं ते नरव्याघ्र पुत्रपौत्रे तवानघ सर्वत्र कुशलं राजा वसिष्ठं प्रत्युदाहरत् विश्वामित्रो महातेजाः वसिष्ठं विनयान्वितः कृत्वोभौ सुचिरं कालं धर्मिष्ठौ ता कथा शुभाः मुदा परमया युक्तौ प्रीयेतां तौ परस्परम् ततो वसिष्ठो भगवान् कथान्ते रघुनन्दन विश्वामित्रमिदं वाक्यम् उवाच प्रहसन्निव आतिथ्यं कर्तुमिच्छामि बलस्यास्य महाबल तव चैवाप्रमेयस्य यथार्हं सम्प्रतीच्छ मे सत्क्रियां तु भवानेतां प्रतीच्छतु मयोध्यताम् राजंस्त्वमतिथिश्रेष्ठः पूजनीयप्रयत्नतः एवमुक्तो वसिष्ठेन विश्वामित्रो महामतिः कृतमित्यब्रवीद् राजा पूजावाक्येन मे त्वया फलमूलेन भगवन् विद्यते यत्तवाश्रमे पाध्येनाचमनीयेन भगवद्दर्शनेन च सर्वथा च महाप्राज्ञ पूजार्हेण सुपूजितः गमिष्यामि नमस्तेस्तु मैत्रेणेक्षस्व चक्षुषा एवं ब्रुवन्तं राजानं वसिष्ठ पुनरेव हि न्यमन्त्रयत धर्मात्मा पुनः पुनरुधारधीः बाडमित्येव गाधेयो वसिष्ठं प्रत्युवाचः यथा प्रियं भगवतः तथास्तु मुनिसत्तम एवमुक्तो महातेजाः वसिष्ठो जपतां वरः आजुहाव तत प्रीतः कल्माशीं धूतकल्मषः एह्येहि शबले क्षिप्रं शृणु चापि वचो मम सबलस्यास्य राजर्षेः कर्तुं व्यवसितोऽस्म्यहम् भोजनेन महार्हेण सत्कारं संविधत्स्व मे यस्य यस्य यथा कामं षड्रसेष्वभिपूजितं तत्सर्वं कामधुक्षिप्रम् अभिवर्षकृते मम रसेनान्नेन पानेन लेह्यचोषेण संयुतम् अन्नानां निचयं सर्वं सृजस्व शबले त्वर इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये च
चतुर्विंशतिसहस्रिकायां संहितायां बालकांडे वसिष्ठातिथ्यं नाम द्विपञ्चाशत् सर्गः।